ज्योतिरसोमृतं ब्रह्म भूर्भुवस्वरोमनन्दकल्याणगुणपरिपणक्षराभिषायत्र विष्णुप्रेरणया विष्णुप्रीत्यार्थं नमस्कार कल्पला पुरा यज्ञोपवीतं रतं पवित्रं प्रजां सहजं प्रस्तात् आयुष्यमग्रं प्रतिमञ्च शुक्रं यज्ञोपवीतयस्मृतेजः। यज्ञोपवीतं भिन्नदन्तं जीर्णं कष्मलदूषणं तेजो दीर्घायुरस्तं। नमस्कार कल्पला अपॉइंटमेंट निಮಗೆ ಪೂರ ಜನ ತೀರ್ಥಸಿಲ್ದೆ ಗಂಧೋದ अस्य श्री यन्त्रमातृका मातृकामस्य दोनों का गंधोद। हलो बीजानि स्वराशक्तया आधारलिङ्गनाम प्रकरणतालुदेव वासान्ते वालमध्ये डङ्कटसहिते कण्ठदेशेश्वराणां हंसं अनुष्ठाभ्यः नमः। ईं हृदयाय नमः। ईं नाभिः सर्वं कंठतले रमां ईं ईं ऊं ऊं ऋं ऋं ये मो मयि नमः। वामनेत्रे दक्षिणासाभ्यो चत्वारि वाक् ब्राह्मणा ये मनीषिणाः तस्य श्री हरिकृष्णार्पणमस्तु। रामदुर्गाय देहाय नमः। दुर्गाय दुर्गाय नारदर्षिः शिरसि लक्ष्मीनरसिंहदेवतार्दे जपे विनियोगः। दुर्गां ध्याय दुर्गध्वनि दुर्वार श्यामला मापितवासो। दुर्गाय महादेव दुर्गाय ओम ह्रीं दुर्गाय महादेव दुर्गाय ह्रीं दुर्गाय महादेव ओम ह्रीं दुर्गाय महादेव दुर्गाय। ओम ह्रीं दुर्गाय ह्रीं दुर्गे अखिलमशत्रु मारे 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 अग्निलय मारे मारे। कात्यायनाद्महे कन्याकुमारी धीमहि तन्नो दुर्गा प्रचोदयात्। कात्यायनाद्महे कन्याकुमारी धीमहि तन्नो दुर्गा प्रचोदयात्। कात्यायनाद्महे कन्याकुमारी कात्यायनाद्महे कन्याकुमारी धीमहि तन्नो दुर्गा प्रचोदयात्। कात्यायनाद्महे कन्याकुमारी कन्याकुमारी धीमहि तन्नो दुर्गा प्रचोदयात्। कात्यायनाद्महे कन्याकुमारी जातवेदस्य श्रीमामस्य स्वस्ति विश्वासपृथिवी बहुदानविश्वासविनोदः जातवेदः सहमानं पूजाधिकार सिद्ध्यर्थं यथाशक्ति तत्तन्मन्त्रजपारादिं भगवान् नारायणाय महामाधवाय. पाद्यसेवनं अपवित्र पवित्रो वा सर्वान् विष्णुप्रेरणया विष्णुप्रीत्यार्थमादो ध्यानमावाहनं चक्रशङ्करः पद्मधरति विश्वरा नारायणाय महामाधवाय आवरण देवताभ्यो हिमालयादिपर्यन्तं सर्वाः केशवाय नारायणाय माधवाय मत्स्याय नमः कूर्माय वराहाय नारसिंहाय नमः महालक्ष्मी नमः कमलासनाय नमः नारायणे नमः तन्द्रिवर्धक्रिया शुभदाय लोकमात्रे नमः महालक्ष्मी नमः नामपूजां समर्पयामि पुष्पान्तपूजा आराधनेन भगवान् सरस्वती कृष्णार्पणमस्तु। सजाओ। त्रिकोणे. शौर्यते नमः, ते नमः, कीर्ते नमः, इच्छाशक्ते नमः, ज्ञानशक्ते नमः, क्रियाशक्ते नमः, रामेश्वर्ये नमः, भगमालिन्ये नमः, सरस्वत्यै नमः, ब्रह्मणे नमः, गौरे नमः, नेत्राय नमः, लक्ष्मी नमः, शिवे नमः, विवेदभैरवाय नमः, सिंहाय नमः, शास्त्राय नमः, सुरथाय नमः, समाधये नमः, ओंकारे नमः, नन्दाय नमः, रक्तदन्तिकाय नमः, शाकम्भरे नमः, वाये नमः, भीमाय नमः, हृदय नमः, हृदयदेवे नमः, शिवदेवे नमः, शिखाविजे नमः, कौशदेवे नमः, रुद्राय नमः, तत्रदेवे नमः, रसदाङ्गभैरवाय नमः, गुरुभैरवाय नमः, चण्डभैरवाय नमः, मोदभैरवाय नमः, भगवद्भैरवाय नमः, कपालभैरवाय नमः, भीषणभैरवाय नमः, कालभैरवाय नमः, इन्द्राय नमः, अग्नये नमः, यमाय नमः, निर्दये नमः, वरुणाय नमः, वायवे नमः, सोमाय नमः, ईशानाय नमः, महालक्ष्मी नमः, महाकाल्ये नमः, महालक्ष्मी नमः, महादेवे नमः, महालक्ष्मी नमः, गणे नमः, सरस्वत्यै नमः, ब्राह्मे नमः, माहेश्वरे नमः, कौमार्यै नमः, वैष्णवे नमः, वाराहे नमः, इंद्राण्ये नमः, चामुण्डाय नमः, महालक्ष्मी नमः, गुरुभ्यो नमः, परमगुरुभ्यो नमः, सिद्धिसमानगुरुभ्यो नमः, महिषासुराय नमः, शत्रुसिंहाय नमः, शत्रुसंगाय नमः, एकवीराय नमः, यज्ञदेवता सुवर्णध्यां चन्द्रां लक्ष्मीं जातवेदो ममावह। आसनं समर्पयामि, पाद्यं समर्पयामि, अर्घ्यं समर्पयामि, आचमनीयं समर्पयामि, स्नानं समर्पयामि, वस्त्रं समर्पयामि। ಪೂರ ಕಡೆ ಚಂದ ಕ್ಲೀನಿಂಗ್ ನೀಟ್ ಸಂಘ ಪಣಿ ತಶ್ ಕೇಳ್ತಾರೆ। पुष्पं समर्पयामि, रूपाकृत्या करिष्ये। कर्दमेन प्रजां धूपं समर्पयामि, दीपं दर्शयामि, नानाविधफलान् निवेदयं निवेदयामि। जायतां प्राणान् ओम नमो नारायणाय रत्नदेवताभ्यो नमः नैवेद्यं समर्पयामि। ओम सरस्वती सरोजस्ते कमलधरां युगन्तमालगोपे भगवति हरिवल्लभे नमोऽस्ते। करोमि यद्य सकलं परस्मै नारायणाय समर्पयेत्। अनेन पञ्चदुर्गा परमेश्वरी सिद्ध्यर्थे दीपप्रतिष्ठापनामभूतः विद्युक्तयन्त्रार्चने भगवान् दशरा श्री यदा प्रीता भवतु तत्स श्रीहरिकृष्णार्पणमस्तु। बृहत्पात्रे चन्द्रनोदकमापूर्य ॐ ह्रीं दुं दुर्गायै नमः। गांठ चुकी बंगार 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 कलस कलशाला कोणाक ते गायताना दोन आहे सर, 5 ते 2. ओम ह्रीं दुर्गायै नमः. गंड मार रहा है. असेल असेल पुरं हलवून दोन मणे मणे. पटकळे तुला काढ दिला. ಖರ್ಚು ಕೊಡ್ತಾಗೆಲ್ಲ ಯಜಮಾನಲ್ಲ. वस्तुप्रेरणया वस्तुप्रीत्यर्थं कुङ्कुमाक्षतां दीपललाटे निधाय ततः दीपप्रतिष्ठापनं च करिष्ये। पूजार्थं हैक्यं भावयेत। मण्डपार्चनं च करिष्ये। ॐ योगमण्डपाय नमः। ॐ योगमण्डपाय नमः। ॐ भोगमण्डपाय नमः। ॐ पद्ममण्डपाय नमः। ॐ वारश्री नमः। वारश्रियै नमः। ॐ भद्राय नमः। भद्राय नमः। सुभद्राय नमः। सुभद्राय नमः। दक्षिणद्वारे द्वारश्री श्रियै नमः। बलाय नमः। बलाय नमः। प्रबलाय नमः। प्रबलाय नमः। पश्चिमद्वारे द्वारश्री श्रियै नमः। चण्डाय नमः। चण्डाय नमः। प्रचण्डाय नमः। प्रचण्डाय नमः। उत्तरद्वारे द्वारश्री श्रियै नमः। जयाय नमः। जयाय नमः। विजयाय नमः। विजयाय नमः। दीक्षुरां क्षेत्रपालाय नमः। ॐ ह्रीं गणपतये गणपतये नमः। दुर्गाय नमः। दुर्गाय नमः। महालक्ष्मी महालक्ष्मी नमः। दुर्गा दुर्गा परमेश्वर्यै नमः। गुरुभ्यो नमः। गणपतये नमः। आधारके नमः। गणपतये नमः। गुणाय नमः। आधारके नमः। सौम्याय नमः। सौम्याय नमः। रुद्राय नमः। रुद्राय नमः। जयाय नमः। आर्याय नमः। उमाय नमः। ज्ञानाय नमः। ज्ञानाय नमः। ऐश्वर्याय नमः। ॐ बम्बलाय नमः। बलाय नमः। प्रबलाय नमः। सुबलाय नमः। महाबलाय नमः। धर्माय नमः। ज्ञानाय नमः। अवैराग्याय नमः। अनेश्वर्याय नमः। सत्वाय नमः। सत्वाय नमः। रजसे नमः। तमसे नमः। आत्मने नमः। अंतरात्मने नमः। परमात्मने नमः। ज्ञानात्मने नमः। मायायै नमः। विद्यायै नमः। उपदायै नमः। बालाय नमः। पद्माय नमः। सूर्यमण्डलाय नमः। सोममण्डलाय नमः। प्रकाशमण्डलाय नमः। आत्मने नमः। अंतरात्मने नमः। परमात्मने नमः। ज्ञानात्मने नमः। तां प्रभायै नमः। प्रभायै नमः। मायायै नमः। जयायै नमः। सूक्ष्मायै नमः। विशुद्धाय नमः। नन्दिन्यै नमः। सुप्रभायै नमः। विजयाय नमः। सर्वसिद्धिप्रदाय नमः। महायुधाय सिंहाय नमः। सकलगुणशक्तियुक्ताय योगपीठस्वरूपाय श्री पञ्चदुर्गापरमेश्वरी नमः। स्वर्णपीठं कल्पयामि। ॐ पीठदेवताभ्यो नमः। जलगन्धपुष्पाक्षतां समर्पयामि। प्राणप्रतिष्ठापनाख्यं कर्म करिष्ये। अस्य श्री प्राणप्रतिष्ठापनामन्त्रस्य ब्रह्मा विष्णुमहेश्वरा ऋषयः। प्रियामेव प्राणाख्या देवता आं बीजं ह्रीं शीघ्रं कीलकम् अस्मिन् दीपे श्री पञ्चदुर्गापरमेश्वर्याः प्राणप्रतिष्ठापनियोगः। ॐ राम हृदयाय नमः। ह्रीं हृदय स्वाहा। रों शिखाविट ह्रीं कवचाय रों नेत्रत्रयाविट प्रभास्त्रायपट रक्तामोदस्तपोदोलसद्रणदोजाद्रुडाग्राब्जि पाशङ्कोदण्डमिशोंशपञ्चबाणान् बिभ्राणा सुखबालान् त्रिनयनलसितापीनमशोराढ्या देवी बालाकमणुसिरि प्राणशक्ति प्राणः। ॐ आं ह्रीं क्रूं हं यं रं लं मं रं सं हं लं घं सोमं सः अस्मिन् दीपे श्री पञ्चदुर्गापरमेश्वर्याः प्राणे प्राणा प्राणे प्राणा प्राणे प्राणा। ॐ आं ह्रीं क्रूं हं यं रं लं वं षं षं सं हं लं क्षं सोमं सः अस्मिन् दीपे श्री पञ्चदुर्गापरमेश्वर्याः जीवयस्तथा जीवयस्तथा जीवयस्तथा। ॐ आं ह्रीं क्रूं हं यं रं लं वं षं षं सं हं लं क्षं सोमं सः अस्मिन् दीपे श्री पञ्चदुर्गापरमेश्वर्याः सर्वेन्द्रियाणि वाङ्मनश्चक्षुश्रोत्र प्राण प्राणवाक् पाणिपादपुष्टापायुनि वचन दान विहरण मनोबुद्धि चित्ताहङ्कार ज्ञानात्मनिर्माः इहैवागत्य समुद्रं तिष्ठन्तु स्वाहा। ज्योत्पश्येम सूर्यं चरन्तं स्वस्ति। ॐ इति पञ्चदशावृत्ति करिष्ये। अथ ध्यानम् अञ्जलौ जलगन्धपुष्पाक्षतां गृहीत्वा श्री पंचदुर्गा परमेश्वरीं ध्यायेत्। ॐ दुर्गां ध्यायेत् दुर्गतिपुरुषं दुर्वादृश्यामलां चन्द्रार्धोज्ज्वलशेखरां त्रिनामपितवा सुभगां चक्रं शङ्खमिषं धनुषसन्धिं कोदण्डबाणांशयो ॐ ह्रीं दुर्गायै नमः। ॐ जातवेदसे वैरोचनीं दुर्गां देवीं शरणमहं प्रपदे सुतरसुतरसे नमस्तरस्तरसे नमो नमः। अग्ने त्वं पारयानुव्योऽस्मान् स्वस्ति दुर्गाणि विश्वा पूष्य पृथिवी बहुलानुवर्व्यवातोकायत्रियाशयोः जातवेदा सिन्धुनां दुर्गादीपशे अग्ने त्रिवनसकृणानोऽस्माकं भवति दुर्णाम् उग्रमग्निं परमासदस्तात् संरक्षाक्षाम देवोति दुरितातिग्निः शत्रून् मारय मां रक्ष रक्ष स्वाहा। ॐ हे आत्मा देवानां गुणसगर्भो यथा वषद्यर्देवैषः ॐ इति प्रणवमत्रयम् उच्चार्य ॐ ॐ ॐ उपचारेण स्वहृदय पङ्कजाद रुद्रमय प्रणवेन बन्धच्छेदं कृत्वा पुनः ॐ परमात्मनि विलिप्य ॐ ह्रीं दुर्गाय नमः। गोदुर्गे अत्रागच्छागच्छ इति चैतन्यं गरस्थपुष्पे अवतीर्य महापद्मनान्दस्ते करुणानन्दविग्रहे सर्वसद्भक्तसलभे सर्वावरणसंयुते यावत्पूजां करिष्यामि तावत् सुस्थिरा भव। आत्मसंस्तमयं शुद्धं त्वामद्या परमेश्वरी अरण्यामिवांशं दीपे आवाहयाम्यहं भगवती त्रिपुरा। ॐ त्वाम् आवाहयामि। अत्र आवाहिता भव आवाहिता भव संस्थापिता भव सन्निहिता भव सन्निरुद्धा भव सन्मुखा भव अवकुण्ठिता भव पूजां ग्रहाण वरदा भव प्रसीद प्रसीद। देवी सानिध्यं प्रार्थयेत्। एहि देवदेवेशे त्रिपुरे देवपूजिते परामृतप्रिये शीघ्रं सानिध्यं कुरु सिद्धये देवेशी भक्तसुलभे सर्वाभरणसंयुते तावत् त्वां पूजयिष्यामि तावत् त्वं सुस्थिरा भव। दुर्गां शताम्बुजां वन्दे भक्तदुर्गार्तिनाशिनीं त्रिलोचनप्रियां साध्वीं त्रिगुणां च त्रिलोचनीं दुर्गे देवी इहागच्छ सानिध्यमिह कल्पय पूजां ग्रहाण सततं योगिनी कोटिभिः सह शङ्कोदकेन ॐ कात्यायिन्यै च विद्महे कन्याकुमारी धीमहि तन्नो दुर्गा प्रचोदयात्। कात्यायनी विद्महे कन्याकुमारी धीमहि तन्नो दुर्गा प्रचोदयात्। कात्यायनी विद्महे कन्याकुमारी धीमहि तन्नो दुर्गा प्रचोदयात्। अर्घ्याणि समर्पयामि। ततो तत्त्वन्यास मातृकान्यास दुर्गा मूलमन्त्रन्यास दुर्गा मूलमन्त्र जातवेदादि पञ्चदुर्गान्यासानि कृत्वा ओम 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 आधारिक नामकृते तालबले शनिवासान्ते वालमध्ये टपकटसहिते कण्ठदेशपुराणं हंसं तत्त्वार्थयुक्तं 50 वर्णमय देवभास्करां शिष्कलामन्विन्दामतरातरां मक्षस्संकृतामृतादि भारतीं तां नमामि। ओम ज्ञानोदयाय नमः। हृदयाभ्यङ्गुष्ठाभ्यः नमः जनिभ्यः नमः हरिभ्याः नमः अनामिकाभ्यः नमः कृष्टाभ्यां नमः। नाभौ शक्रमस्ते ओम यम यम हृदय षट्बलते खं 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 तं यं च कंठदलेश्वर शक्रे मां मी मू मू भ्रूं भ्रूं ये मो मयि मो मम महामुक्षं महामूर्त्यं महापाले ह्रीं नमः नेत्रयोः कर्णयोः आस्ये ओम नमः। कुक्षो वनु संदेशो वाम संदेशो दानसामि ओम ओम राम दुर्गा हृदयाय नमः। ह्रीं दुर्गाय हृदय स्वाहा ह्रीं दुर्गाय शिखाय ह्रीं दुर्गाय कोशां ह्रीं दुर्गाय कोशां हरद्राव्यस्त्राण दुर्गा मन्त्रस्य नारदर्षिः मूलदुर्गा देवता जपे विनियोगः। ओम नारदर्षि शिरसि देवकाचन्दः मुखे दुर्गा लक्ष्मी नरसिंहदेवता जपे हृदये विनियोगः। दुर्गां ध्यातुरुद्रशमनिन्द्रुवादन श्यामलाद्रमामितवासवसं चक्रं शङ्खविषं धनुश्च ददतीं कोदण्डबाणाशे पञ्चास्यात् रक्तवर्णां ध्वजा कोटिसूर्यप्रकाश बिभ्राणा त्रिशिखा शरदरक्तोत्थाम गुडालपद्मासरस्तपायानोैर्वृतस्तासिद्धपञ्चान् ओम उपास्महे नृसिंहाख्यं ब्रह्म वेदान्तगोचरं भूयो लाल संसारचेदहेतुं जगद्गुरुं। ओम ह्रीं दुर्गाय नमः ह्रीं दुर्गाय नमः ह्रीं दुर्गाय नमः ह्रीं दुर्गाय नमः ह्रीं दुर्गाय नमः। ओम ह्रीं दुर्गाय नमः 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 ह्रीं दुर्गाय। ओम ह्रीं दुर्गाय नमः ह्रीं दुर्गाय नमः ह्रीं दुर्गाय नमः ह्रीं दुर्गाय नमः ह्रीं दुर्गाय नमः। ओम ह्रीं दुर्गे नमः शत्रून् मारय मारय मां रक्ष रक्ष स्वाहा। ह्रीं दुर्गे शत्रून् मारय मारय मां रक्ष मारय मां रक्ष स्वाहा। ह्रीं दुर्गे नमः शत्रून् मारे मारे मां रक्ष रक्ष स्वाहा। ॐ ह्रीं दुर्गे अग्निमूर्तोर् मारे मारे मां रक्ष रक्ष ओम ह्रीं दुर्गे अग्निमूर्तोर् मारे मारे मां रक्ष रक्ष स्वाहा। ॐ ह्रीं दुर्गे अग्निमूर्तोर् मारे मारे मां रक्ष रक्ष स्वाहा। ह्रीं दुर्गे अग्निमूर्तोर् मारे मारे मां रक्ष रक्ष स्वाहा। ॐ ह्रीं दुर्गे अग्निमूर्तोर् मारे मारे मां रक्ष रक्ष स्वाहा। ह्रीं दुर्गे अग्निमूर्तोर् मारे मारे मां रक्ष रक्ष स्वाहा। ह्रीं दुर्गे अग्निमूर्तोर् मारे मारे मां रक्ष रक्ष ह्रीं दुर्गे अग्निमूर्तोर् मारे मारे मां रक्ष रक्ष स्वाहा। ॐ ह्रीं दुर्गे अग्निमूर्तोर् मारे मारे मां रक्ष रक्ष ओम ह्रीं दुर्गे अग्निमूर्तोर् मारे मारे मां रक्ष रक्ष स्वाहा। ॐ ह्रीं दुर्गे अग्निमूर्तोर् मारे मारे मां रक्ष रक्ष स्वाहा। ह्रीं दुर्गे अग्निमूर्तोर् मारे मारे मां रक्ष रक्ष स्वाहा। ॐ ह्रीं दुर्गे अग्निमूर्तोर् मारे मारे मां रक्ष रक्ष ओम ह्रीं दुर्गे अग्निलेवं मारे मारे मां रक्ष रक्ष स्वाहा। दुर्गे अग्निमूर्तोर् मारे मारे मां रक्ष रक्ष स्वाहा। ओम ह्रीं दुर्गे अग्निमूर्तोर् मारे मारे मां रक्ष रक्ष स्वाहा। ॐ ह्रीं दुर्गे अग्निमूर्तोर् मारे मारे मां रक्ष रक्ष ओम ह्रीं दुर्गे अग्निमूर्तोर् मारे मारे मां रक्ष रक्ष स्वाहा। ॐ ह्रीं दुर्गे अग्निमूर्तोर् मारे मारे ओम ह्रीं दुर्गे अग्निमूर्तोर् मारे मारे मां रक्ष रक्ष स्वाहा। ॐ जातवेदसेतुर्मां सुमराजनिजातवेदाः सनपूर्वाणि प्रमाणाभिर्मृदाग्निः। ओम जातवेदसे स्नुमामसुमरातियतो निदाहाति वेदाः सन्दृगान् विश्वानावेव सिन्दृदाग्निः। ओम जातवे स्नुमामसुमरातियतो निदाहाति वेदाः सन्दृगान् विश्वानावेव सिन्दृदाग्निः। ओम जातवे स्नुमामसुमरातियतो निदाहाति वेदाः दुर्गान् विश्वानावेव सिन्दृदाग्निः। ओम जातवे स्नुमामसुमरातियतो निदाहाति वेदाः सन्दृगान् विश्वानावेव सिन्दृदाग्निः। ओम जातवे स्नुमामसुमरातियतो निदाहाति वेदाः दुर्गान् विश्वानावेव सिन्दृदाग्निः। ओम जातवे स्नुमामसुमरातियतो निदाहाति वेदाः दुर्गान् विश्वानावेव सिन्दृदाग्निः। ओम जातवे स्नुमामसुमरातियतो निदाहाति वेदाः दुर्गान् विश्वानावेव सिन्दृदाग्निः। जातवे स्नुमामसुमरातियतो निदाहाति वेदाः दुर्गान् विश्वानावेव सिन्दृदाग्निः। ओम जातवे स्नुमामसुमरातियतो निदाहाति वेदाः दुर्गान् विश्वानावेव सिन्दृदाग्निः। ओम जातवे स्नुमामसुमरातियतो निदाहाति वेदाः दुर्गान् विश्वानावेव सिन्दृदाग्निः। ओम तामग्निवर्णातपसा ज्वलति वैरोचनीं कर्मलिष्टां दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसि तरसे नमः सुतरसि तरसे नमो नमः। ओम तामग्निवर्णातपसा ज्वलति वैरोचनीं कृष्णां दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसि तरसे नमः सुतरसि तरसे नमो नमः। ओम तामग्निवर्णातपसा ज्वलति वैरोचनीं कर्मलिष्टां दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसि तरसे नमः सुतरसि तरसे नमो नमः। ओम तामग्निवर्णातपसा ज्वलति वैरोचनीं कर्मलेजुष्टां दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसि तरसे नमः सुतरसि तरसे नमो नमः। ओम तामग्निवर्णां तपसा ज्वलन्ति वैरोचनीं कर्मलेजुष्टां दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसि तरसे नमः सुतरसि तरसे नमो नमः। ओम तामग्निवर्णां तपसा ज्वलन्ति वैरोचनीं कर्मलेजुष्टां दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसि तरसे नमः सुतरसि तरसे नमो नमः। ओम तामग्निवर्णां तपसा ज्वलन्ति वैरोचनीं कर्मलेजुष्टां दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसि तरसे नमः सुतरसि तरसे नमो नमः। ओम तामग्निवर्णां तपसा ज्वलन्ति वैरोचनीं कर्मलेजुष्टां दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसि तरसे नमः सुतरसि तरसे नमो नमः। ओम अग्ने त्वं पारयानुव्योऽस्मान् स्वस्ति विदुर्गाणि विश्वा अपुष्य पृथिवी बहुलानुर्वी भवातोकायतनयाय संयोः। ओम अग्ने त्वं पारयानुव्योऽस्मान् स्वस्ति विदुर्गाणि विश्वा अपुष्य पृथिवी बहुलानुर्वी भवातोकायतनयाय संयोः। ओम अग्ने त्वं पारयानुव्योऽस्मान् स्वदुर्गाणि विश्वा अपुष्य पृथिवी बहुलानुर्वी भवातोकायतनयाय संयोः। ओम अग्ने त्वं पारयानुव्योऽस्मान् स्वदुर्गाणि विश्वा अपुष्य पृथिवी बहुलानुर्वी भवातोकायतनयाय संयोः। ओम अग्ने त्वं पारयानुव्योऽस्मान् स्वदुर्गाणि विश्वा अपुष्य पृथिवी बहुलानुर्वी भवातोकायतनयाय संयोः। ओम विश्वादिनो दुर्गः जातवेदः सिन्धुन्ननामा दुरिताति पर्षे अग्नि अत्र नु सा गृणानो अस्माकं भवति तनूनाम्। ओम विश्वादिनो दुर्गः जातवेदः सिन्धुन्नामा दुरिताति पर्षे अग्नि अत्र नु सा गृणानो अस्माकं भवति तनूनाम्। ओम विश्वादिनो दुर्गः जातवेदः सिन्धुन्नामा दुरिताति पर्षे अग्नि अत्र नु सा गृणानो अस्माकं भवति तनूनाम्। ओम विश्वादिनो दुर्गः जातवेदः सिन्धुन्नामा दुरिताति पर्षे अग्नि अत्र नु सा गृणानो अस्माकं भवति तनूनाम्। ओम विश्वादिनो दुर्गः जातवेदः दुरिताति पर्षे अग्नि अत्र नु सा गृणानो अस्माकं भवति तनूनाम्। ओम विश्वादिनो दुर्गः जातवेदः दुरिताति पर्षे अग्नि अत्र नु सा गृणानो अस्माकं भवति तनूनाम्। ओम विश्वादिनो दुर्गः जातवेदः दुरिताति पर्षे अग्नि अत्र नु सा गृणानो अस्माकं भवति तनूनाम्। ओम विश्वादिनो दुर्गः जातवेदः दुरिताति पर्षे अग्नि अत्र नु सा गृणानो अस्माकं भवति तनूनाम्। ओम प्रतराजितकं सहमानमुग्रमग्रीं परमासदस्तात् समुक्षाक्षामदेवदुर्दातग्निः। प्रतनाजितकं सहमानमुग्रमग्रीं परमासदस्तात् समुक्षाक्षामदेवदुर्दातग्निः। प्रतनाजितकं सहमानमुग्रमग्रीं परमासदस्तात् विश्वाक्षामदेवदुर्दातग्निः। ओम प्रतनाजितकं सहमानमुग्रमग्रीं परमासदस्तात् समुक्षाक्षामदेवदुर्दातग्निः। ओम प्रतनाजितकं सहमानमुग्रमग्रीं परमासदस्तात् समुक्षाक्षामदेवदुर्दातग्निः। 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 प्रतनाजितकं सहमानमुग्रमग्रीं हेम परमासदस्तात् समुक्षाक्षामदेवदुर्दातग्निः। ओम प्रतनाजितकं सहमानमुग्रमग्रीं परमासदस्तात् समुक्षाक्षामदेवदुर्दातग्निः। ओम प्रतनाजितकं सहमानमुग्रमग्रीं परमासदस्तात् समुक्षाक्षामदेवदुर्दातग्निः। प्रतनाजितकं सहमानमुग्रमग्रीं परमासदस्तात् समुक्षाक्षामदेवदुर्दातग्निः। ओम कात्यायनी ज्योतिमहे कन्याकुमारी धीमहि तन्नो दुर्गा प्रचोदयात्। ओम कात्यायनी ज्योतिमहे कन्याकुमारी धीमहि तन्नो दुर्गा प्रचोदयात्। ओम कात्यायनी ज्योतिमहे कन्याकुमारी धीमहि तन्नो दुर्गा प्रचोदयात्। ओम कात्यायनी च विद्महे कन्याकुमारी धीमहि तन्नो दुर्गा प्रचोदयात्। ओम कात्यायनी च विद्महे कन्याकुमारी धीमहि तन्नो दुर्गा प्रचोदयात्। ओम कात्यायनी च विद्महे कन्याकुमारी धीमहि तन्नो दुर्गा प्रचोदयात्। ओम ह्रीं दुर्गे मारे मारे मां रक्ष रक्ष स्वाहा। ओम ह्रीं दुर्गे मारे मारे मां रक्ष रक्ष स्वाहा। ह्रीं दुर्गे मारे मारे मां रक्ष रक्ष स्वाहा। ह्रीं दुर्गे मारे मारे मां रक्ष रक्ष स्वाहा। ओम ह्रीं दुर्गे मारे मारे मां रक्ष रक्ष स्वाहा। ओम ह्रीं दुर्गे मारे मारे मां रक्ष रक्ष स्वाहा। ओम ह्रीं दुर्गे मारे मारे मां रक्ष रक्ष स्वाहा। ओम ह्रीं दुर्गे मारे मारे मां रक्ष रक्ष स्वाहा। ओम ह्रीं दुर्गे मारे मारे मां रक्ष रक्ष स्वाहा। श्रीं दुर्गाय नमः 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 श्रीं दुर्गाय नमः। ओम धमार्याय नमः धमार्याय नमः धमार्याय नमः धमार्याय नमः धमार्याय। ओम भीम देवी नमः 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 भीम देवी नमः। भगवती मातम भगवती मातम भगवती मातम भगवती मातम भगवती मातम भगवती मातम भगवती। ओम धम भगवते नमः धम भगवते नमः धम भगवते नमः धम भगवते नमः धम भगवते नमः। ओम जाम कन्यकाय नमः। सानिध्यं प्रार्थये यदा कुलोत्र जपाराधन भगवान् विभो सकल साम्भक्त्या पुर्यां देवगीर्यादिमाद ओम पूजां साम्पुरीतमत्रस्प्रभागनार्जन भक्तस्य पूजां गृहीत्वा मां भो नारायणोऽस्ति पदार्थप्रार्थना प्रसन्नो भवतु कृपया भक्तवत्सले प्रार्थनां समर्पयामि प्रार्थनां समर्पयामि। मूलमन्त्रादिदेवतां लक्ष्मीं उमां देवी महामायां चिन्तयेत परिशग्नि दशभुजां सर्वकामदुकां शिवां ओम कात्यायनीं ध्यायामि ध्यानं समर्पयामि। त्वां पूजार्थं परमेश्वरी आवाहिता भव शिवे देवी चक्षुत्रयात्मिके ओम हिरण्यवर्णामरेणि सुवर्णरजतां चन्द्रां लक्ष्मीं जात वेदो ममावह। आवाहयामि आवाहनं समर्पयामि। यस्या विण्यवेन्दामश्वं पुरुषानहं विद्यवासिनी नमासनं समर्पयामि। श्रियं देवी भवे श्रीमा देवी युषां पाद्यं समर्पयामि। पद्मे स्थितां पद्मवर्णां तामिहो भवे श्रियं अर्घ्यं समर्पयामि। ओम श्री पंचदुर्गा परमेश्वरी नमः मधुपर्कं समर्पयामि। मधुपर्कं समर्पयामि। यमुना च सरस्वती देशाशमनीयार्कम् आनीतं गोविन्दमम चन्द्राम्रभासाडदादुरन्दुर्लोके देवीष्टां दारा तां पद्मिनीं शरणमहं प्रपदे लक्ष्मीर्मृदां तां वृणोमि। आचमनीयं समर्पयामि। दत्तं मलाकरणार्थं स्नानं कुरु परमेश्वरी मलापहाय मा पञ्चामृतस्नानं समर्पयामि। इति ईशाः प्रथमाभिरक्षति कृतम् महस्समुद्रं वरुणस्तिरोदधे तीरायच्छैः कुर्वणेति स्वार्भं नानारत्न प्रभादेवी नानाशस्त्रास्त्रधारिणि स्नानार्थं मया दत्तं नानागन्धोदकं शुभं फलोदकस्नानं समर्पयामि। पुनराचमनीयं समर्पयामि। तस्य फलार्थफलानुदत्तो मायान्तरायाश्च मायालक्ष्मीः स्नानं समर्पयामि। सर्वाङ्गाभरणं श्रेष्ठं वसनं परिधीयतां ॐ उपैतुमादेव प्रादुर्भूतराज्ञीर्तिं वृद्धिं ददातु मे। ॐ श्री दुर्गा परमेश्वरी नमः। वस्त्रं समर्पयामि। अनर्घं च सुखप्रदं पदर्थम् उपवस्त्रं च देवेशी प्रतिक्रियतां उपासके प्रदाये नमः। उपवस्त्रं समर्पयामि। नानावरणं विचित्रितं दिव्यं परमसौभाग्यं कञ्चुकी देवी धारिता कालिकायै नमः। कञ्चुकीं समर्पयामि। कंठसूत्रं समर्पयामि। नासिकाभरणं समर्पयामि। ताडपत्रं समर्पयामि। हस्तालङ्करणार्थाय कङ्कणं समर्पयामि। निवासिनीं। दुःखहारिणे नमः। हरिद्रां हरिद्रां समर्पयामि। हरिद्रकुं कैसो। जपा कुसुमसन्निभम् अनुरक्ताय नमः। कुङ्कुमं समर्पयामि। गज्जलमनवनीताढ्यं शुद्धकर्पूरमिश्रितं ग्रहाणने कुभूषात्तं दत्तं सर्वशलाकया कृष्णाय नमः। गज्जलं समर्पयामि। गज्जलं समर्पयामि। श्रीणां श्रीमन्तभूषणं मातर्विदां ग्रहाणविरुन्दिके विन्ध्यवासिनी नमः। सिन्धूरं समर्पयामि। सिन्दूरं समर्पयामि। नानारत्ननिर्मितं ग्रहाण देवदेवी त्वं प्रसीद परमेश्वरी अलङ्कृताय नमः। नानाविध अलङ्कारान् समर्पयामि। अभूतिं समृद्धि च सर्वानिर्णमे ग्रहात् सरस्वत्यै नमः। नानाभरणानि समर्पयामि। माल्यादीनि सुगन्धीनि कर्पूरागर्वासितं मया निवेदितं भक्त्या चन्दनं प्रतिगृह्यत। गन्धद्वारान्तरादृढान् नित्यपुष्टान् गृहिणीम् ईश्वरीं सर्वभूतानां तामिहोपहूय श्रियं श्रीपञ्चदुर्गा परमेश्वरी नमः। गन्धं समर्पयामि। गोरोचनं चन्दनदेवदारु कर्पूरकृष्णागुरुनागराणि कस्तूरिका केसरमिश्रितानि ग्रहाणदेवेशि मयार्पितानि अष्टैश्वर्यप्रदायि नमः। अष्टगन्धं समर्पयामि। ॐ अक्षताश्च सुरश्रेष्ठे कुङ्कुमेन विराजिताः मया निवेदिता भक्त्या प्रीत्यर्थं प्रतिगृहीता। ॐ स्थितिप्रदायि नमः। अक्षतान् समर्पयामि। मन्दारपारिजातादि पाटलीकेतकानि च जाति चम्पकपुष्पाणि ग्रहाणे मानि शोभिते। ॐ श्री पञ्चदुर्गा परमेश्वरी नमः। पुष्पाणि समर्पयामि। दुर्वादरे श्यामले त्वं महिरूपं हरिप्रिये अतो दूर्वाभिर्भवति पूजयामि सदाशिवे। दुर्गमापत्हारिण्ये नमः। दुर्वाङ्कुरान् समर्पयामि। अमृतोद्भव श्रीवक्षः महादेवप्रिय सदा बिल्वपत्रं प्रयच्छामि। पवित्रं तु सुरेश्वरी अमृताय नमः। बिल्वपत्राणि समर्पयामि। ॐ मनसक्काममाकोतिं वाच सत्यमढिमि पशूनां रूपमन्यस्य मयि श्रीश्रेतामिषः सर्वसिद्धिदाय नमः। पत्रपुष्पं समर्पयामि। अथ आवरणपूजां करिष्ये। ॐ राम हृदयाय दुर्गाय हृदयाय नमः। ॐ ह्रीं दुर्गाय शिरसि स्वाहा। ॐ रूं दुर्गाय शिखाय वषट्। ॐ रैं दुर्गाय कवचाय हुम। ॐ रौं दुं दुर्गाय नेतृत्र्याय वषट्। ॐ रः दुर्गाय अस्त्राय फट्। अभीष्टसिद्धिमे देहि शरणागतवत्सले भक्त्या समर्पये तुभ्यं प्रथमावरणार्चनं श्री पञ्चदुर्गा परमेश्वरी नमः। प्रथमावरणपूजां समर्पयामि। ॐ जयाय नमः। ॐ इं जयाय नमः। ॐ किं कीर्तिये नमः। ॐ प्रीं प्रीत्ये नमः। ॐ प्रं प्रभाय नमः। ॐ श्रं श्रद्धाय नमः। ॐ में मेधाय नमः। ॐ श्रुं श्रुत्यै नमः। अभीष्टसिद्धिमे देहि शरणागतवत्सले भक्त्या समर्पये तुभ्यं द्वितीयावरणार्चनं श्री पञ्चदुर्गा परमेश्वरी नमः। द्वितीयावरणपूजां समर्पयामि। ॐ रं चक्राय पट्टमः। ॐ शं शङ्खाय पट्टमः। ॐ गं गदाय पट्टमः। ॐ खं खड्गाय पट्टमः। ॐ पां पाशाय पट्टमः। ॐ अं अङ्कुशाय पट्टमः। ॐ शं शराय पट्टमः। ॐ धं धनुषे पट्टमः। अभीष्टसिद्धिमे देहि शरणागतवत्सले भक्त्या समर्पये तुभ्यं तृतीयावरणार्चनं श्री पञ्चदुर्गा परमेश्वरी नमः। तृतीयावरणपूजां समर्पयामि। ॐ लम्बिन्द्राय सुराधिपते पीतवर्णाय वज्रहस्ताय ऐरावतवाहनाय शचीसहिताय सशक्तिसायुधाय साङ्गाय सपरिवाराय सर्वालङ्कारपूजिताय श्री पञ्चदुर्गा परदाय नमः। ॐ अग्ने तेजोधिपते स्वर्णवर्णाय शक्तिहस्ताय मेषवाहनाय स्वाहादेहि सहिताय दुर्गा पार्षदाय नमः। ॐ शम्यमाय धर्माधिपते कृष्णवर्णाय पाशहस्ताय महिषवाहनाय श्यामलाय सहिताय श्री पञ्चदुर्गा पार्षदाय नमः। ॐ शं निरते रक्षोधिपते नीलवर्णाय खड्गहस्ताय नरवाहनाय कालिकासहिताय सशक्तिसाङ्गाय सपरिवाराय श्री पञ्चदुर्गा पार्षदाय नमः। ॐ ओं वर्णाय जलाधिपते श्वेतवर्णाय पाशहस्ताय मकरवाहनाय पद्मिनी सहिताय सशक्तिसाङ्गाय सपरिवाराय श्री पञ्चदुर्गा पार्षदाय नमः। ॐ यं वायवे प्राणाधिपते धूम्रवर्णाय गदास्ताय हरिणवाहनाय मोहिनी सहिताय सशक्तिसाङ्गाय सपरिवाराय श्री पञ्चदुर्गा पार्षदाय नमः। ॐ संसोमाय नक्षत्राधिपते हरितवर्णाय कुमुदहस्ताय रथवाहनाय चित्रिणी सहिताय सशक्तिसाङ्गाय सपरिवाराय श्री पञ्चदुर्गा पार्षदाय नमः। हं ईशानाय विद्याधिपते स्फटिकवर्णाय शूलहस्ताय वृषभवाहनाय गौरी सहिताय सशक्तिदाङ्गाय सपरिवाराय श्री पञ्चदुर्गा पार्षदाय नमः। अमनन्ताय पातालाधिपति चित्रवर्णाय चित्रहस्ताय कूर्मवाहनाय वारुणी सहिताय सशक्तिसाङ्गाय सपरिवाराय श्री पञ्चदुर्गा पार्षदाय नमः। ब्रह्मणे सत्यलोकाधिपति वरुणवर्णाय पद्महस्ताय हंसवाहनाय ब्रह्माणि सहिताय सशक्तिसाङ्गाय सपरिवाराय श्री पञ्चदुर्गा पार्षदाय नमः। अभीष्टसिद्धिमे देहि। शरणागतवत्सले भक्त्या समर्पयितुभ्यं चतुर्थावरणार्चनं श्री पंचदुर्गा परमेश्वरी नमः। चतुर्थावरण पूजां समर्पयामि। ओम वज्राय नमः, ओम शक्तये नमः, ओम दण्डाय नमः, ओम खड्गाय नमः, ओम पाशाय नमः, ओम अंकुशाय नमः, ओम शराय नमः, ओम धनुषे नमः, ओम चक्राय नमः, ओम पद्माय नमः, ओम सोमेशान मध्ये ओम क्लीं मुण्डिन्ये नमः। अभीष्टसिद्धिमे देहि शरणागतवत्सले भक्त्या समर्पयितुभ्यं पंचमावरणार्चनं श्री पंचदुर्गा परमेश्वरी नमः। पंचमावरण पूजां समर्पयामि। चतुष्षष्टि योगिनी पूजां करिष्ये। ओम जयाय नमः, ओम विजयाय नमः, ओम जयन्ती नमः, ओम अपराजिताय नमः, ओम दिव्ययोगिन्ये नमः, ओम महायोगिन्ये नमः, ओम गणेश्वरी नमः, ओम प्रेतवासिन्ये नमः, ओम डाकिन्ये नमः, ओम शाकिन्ये नमः, ओम कालिक्ये नमः, ओम कालरात्रि नमः, ओम निशाचर्ये नमः, ओम रौद्रकाल्ये नमः, ओम भुवनेश्वरी नमः, ओम ऊर्ध्वकेशे नमः, ओम विरूपाक्षे नमः, ओम कुष्माण्डी नमः, ओम नरभोगिन्ये नमः, ओम आर्याय नमः, ओम भीषण्ये नमः, ओम त्रिपुरान्तक्ये नमः, ओम भैरव्ये नमः, ओम क्रोधिन्ये नमः, ओम वटुकाय नमः, ओम वीरभद्राय नमः, ओम धूम्राक्षे नमः, ओम राक्षसे नमः, ओम कलहप्रियाय नमः, ओम घोररक्ताक्षे नमः, ओम विश्वरूपिण्ये नमः, ओम भयङ्कर्ये नमः, ओम वीरकुमार्ये नमः, ओम चण्डाय नमः, ओम वाराहे नमः, ओम मुण्डधारिण्ये नमः, ओम कट्वाङ्गिन्ये नमः, ओम दीर्घलम्बोष्टे नमः, ओम मालिन्ये नमः, ओम मन्त्रयोगिन्ये नमः, ओम करालिन्ये नमः, ओम चक्रिण्ये नमः, ओम महामायाय नमः, ओम रोमजङ्गाय नमः, ओम काकदृष्टे नमः, ओम भुवनेश्वर्ये नमः, ओम केशिन्ये नमः, ओम प्राणहारिण्ये नमः, ओम अधोमुखे नमः, ओम मुण्डाग्रधारिण्ये नमः, ओम काङ्क्षिण्ये नमः, ओम प्रेतभूषिण्ये नमः, ओम दुर्जटिन्ये नमः, ओम विकल्पिन्ये नमः, ओम कपालिन्ये नमः, ओम मेदिन्ये नमः, ओम कङ्काल्ये नमः, ओम ताटक्ये नमः, ओम यमदूत्ये नमः, ओम लोलाय नमः, ओम वाराहे नमः, ओम सर्वतोमुखे नमः। पंचदुर्गा परमेश्वरी नमः। चतुष्षष्टि योगिनी पूजां समर्पयामि। अथांग पूजां करिष्ये। ओम श्री वाराहि नमः पादौ पूजयामि। ओम श्री माहेन्द्री नमः जान्ये पूजयामि। ओम श्री ब्राह्मी नमः गुह्यं पूजयामि। ओम श्री जगन्मायाय नमः नाभिं पूजयामि। ओम श्री सरस्वती नमः हृदयं पूजयामि। ओम श्री शिवदूती नमः हस्तां पूजयामि। ओम श्री इंद्राण्ये नमः मुखं पूजयामि। ओम श्री शताक्षी नमः कर्णौ पूजयामि। ओम श्री चामुण्डाय नमः जङ्घे पूजयामि। ओम श्री बागेश्वरी नमः उरौ पूजयामि। ओम श्री कालरात्रि नमः कटिं पूजयामि। ओम श्री माहेश्वरी नमः कुक्षिं पूजयामि। ओम श्री कात्यायनी नमः कण्ठं पूजयामि। ओम श्री नारसिंहे नमः बाहु पूजयामि। ओम श्री शिवाय नमः नासिकां पूजयामि। ओम श्री त्रिपुरहन्ते नमः नेत्रे पूजयामि। ओम श्री परमेश्वरी नमः ललाटं पूजयामि। ओम श्री शाकम्भरी नमः शिरः पूजयामि। ओम श्री पंचदुर्गा परमेश्वरी नमः सर्वाङ्गं पूजयामि। अथ नाम पूजा। ओम श्री दुर्गायै नमः। ओम श्री चण्डिकायै नमः। ओम श्री शाकंभर्यै नमः। ओम श्री भूतिदायिन्यै नमः। ओम श्री नारायण्यै नमः। ओम श्री भद्रकाल्यै नमः। ओम श्री शिवदूत्यै नमः। ओम श्री महामायाय नमः। ओम श्री महालक्ष्मी नमः। ओम श्री योगनिद्राय नमः। ओम श्री पंचदुर्गा परमेश्वरी नमः। नाम पूजां समर्पयामि। अष्टोत्तरशतनाम पूजां करिष्ये। आता सकडाने सांगू येता फक्त नाही सांगू जाय नाही जाल्यार ओम श्री दुर्गाय नमः म्हणचे येता। ओम श्री दुर्गाय नमः। ओ दारिद्र्यशमन्ये नमः। दुरितग्न्ये नमः। दुरासदाय नमः। लक्ष्मी नमः। ओम लज्जाय नमः। श्री महाविद्याय नमः। श्री श्रद्धाय नमः। पुष्ट्यै नमः। स्वधाय नमः। ध्रुवाय नमः। महारात्र्यै नमः। महामायाय नमः। मेधाय नमः। मात्रे नमः। सरस्वत्यै नमः। शिवाय नमः। शशिधराय नमः। शान्ताय नमः। शाम्भव्यै नमः। भूतिदायिन्यै नमः। तामस्यै नमः। नियताय नमः। नार्यै नमः। काल्यै नमः। नारायण्यै नमः। कलायै नमः। ब्राह्म्यै नमः। वीणाधराय नमः। वाण्यै नमः। शारदाय नमः। हंसवाहिन्यै नमः। त्रिशूलिन्यै नमः। त्रिनेत्राय नमः, ईशानाय नमः, त्रयै नमः, त्रेतामायाय नमः, शुभाय नमः, शङ्किन्ये नमः, चक्रिण्ये नमः, घोराय नमः, कराल्यै नमः, मालिन्यै नमः, मत्यै नमः, माहेश्वर्यै नमः, महेश्वासाय नमः, महिषग्ने नमः, मधुव्रताय नमः, मयूरवाहिन्यै नमः, नीलाय नमः, भारत्यै नमः, भास्वाम्बराय नमः, पीताम्बरधराय नमः, पीताय नमः, कौमार्यै नमः, पीवरस्तन्यै नमः, रजन्यै नमः, राधिन्यै नमः, रक्तायै नमः, गदिन्यै नमः, घण्टिन्यै नमः, प्रभायै नमः, शुम्भग्ने नमः, सुभगाय नमः, सुब्रुवे नमः, निशुम्भप्राणहारिण्यै नमः, कामाक्ष्यै नमः, कामुकाय नमः, कन्यायै नमः, रक्तबीजनिपातिन्यै नमः, सहस्रवदनाय नमः, सन्ध्याय नमः, साक्षिण्यै नमः, शाङ्कर्यै नमः, द्युतये नमः, भार्गव्यै नमः, वारुण्यै नमः, विद्यायै नमः, धरायै नमः, धरासुरार्चितायै नमः, गायत्र्यै नमः, गायत्र्यै नमः, गङ्गायै नमः, दुर्गायै नमः, गीत वनस्पत्यो रसोद्धूपो गन्धाढ्यो गन्धोत्तमः आघ्राणदेवदेवेश धूपोऽयं प्रतिगृह्यताम्। ॐ सुगुग्गुलं गुरुशीरं गन्धादिसुमनोहरं धूपं ग्रहाण देवेशे दुर्गे देवी नमोऽस्ते। अर्धमेन प्रजाभूत्पादनं वासे मिङ्गुले मातरं पदुमालिनी श्रीपञ्चदुर्गा परमेश्वरी नमः। भट्टसूत्रोद्धलं दुर्गं गोग्रतेन समन्वितं दीपं दानप्रदं देवी प्रेहतां प्रेहतेन आपसृजन्तचिग्धानि चक्रीतवसमे गृहे निच देवे मातरं शिवं वासे मे कुले पद्मिकाय नमः। दीपं समर्पयामि। जुषाण देवी नैवेद्यं नानाभक्षसमन्वितं परमान्नमया दत्तं सर्वाभीष्टं प्रयच्छमि। श्रीपञ्चदुर्गा परमेश्वरी नमः। ॐ नैवेद्यं समर्पयामि। केळी దాన్ని మాత్ర దాన్ని ಸುತ್ತ ಕಟ್ಟದ ಮಿಸ್ దాన్ని పుష్ప पुष्पांजली भट माम करता म्हणून దాన్ని एक मात्र घालची हांगा केळी पान दवर पुरो कडेन आनी भट मामा बीस करे। संदेशा तितलें पळय. बरोबर पळय न्ही. हरि ओम. आता दुर्गा नमस्काराचे कार्यक्रमांतो पुरुष वर्ग धर्म मनशे प्रदक्षिण काढून रब्बील कडेन नमस्कार घालता ती, तशीच ती बैल मनशांनी थंय रब्बील कडेन प्रदक्षिण काडून नमस्कार घालका. यजमान मात्र यजमान बसील तसले यजमान प्रदक्षिण काणांगा दिवलीक नमस्कार घालता ती. त्यानंतर लास्टाक 5 प्रदक्षिणा सगळ्यांक जे करच्याक अनुकूल आसता. आता सर्वेक तुम्ही तुम्ही अनुकूल कोणचे दूर दूर रबुका तवळे रब्बील कडेन प्रदक्षिण काडून तुमकां कशी नमस्कार घालतात की तशी नमस्कार घाला. डरल मनशांनी तशीची तुमगेले अनुकूल करून रबा प्रदक्षिणा नमस्कार पुष्पांजली प्रारंभ जाता. भटमाम पुष्पांजली देवा अर्पण करतात, मंत्र सांगता ती. तुम्ही रब्बील कडेन तुमकां जल तशी नमस्कार प्रदक्षिण घालका. हरि ओम. सचिन 13 12 1 2 आता पुष्पांजली प्रदक्षिण नमस्कार. पुष्पांजली घालतो, पुष्पांजली घालतो. श्री विष्णुनारायण प्रदक्षिणा नमस्कार पुष्पांजलि प्रदानं करिष्ये. अस्य श्री पंचदुर्गा परमेश्वरी मन्त्रस्य मारीचकशबर्षिः त्रिष्टुप्छन्दः श्री पंचदुर्गा परमेश्वरी देवता तुं बीजं ह्रीं शक्तिः जपे विनियोगः. ओम जातवेरसी सुमरातिदुर्गाः सनः परशदुर्गाण विश्वाना विवचन्द्रतात्यग्निः. ओम जातवेरसे अंगुष्ठाभ्यां नमः. ओम जातवेरसे सुनवामसुमङ्गुष्ठाभ्यां नमः। ओम अरातीयतो तर्जनीभ्यां नमः। ओम निदाहाति वेदाः मध्यमाभ्यां नमः। ओम सनपरिषदि अनामिकाभ्यां नमः। ओम दुर्गाणि विश्वाकनिष्ठिकाभ्यां नमः। ओम नामीवसिन्धुदात्रिः करतरकरपृष्ठाभ्यां नमः। अथ अङ्गन्यासः। ओम जातवेरसे सुनवामसुमं हृदयाय नमः। ओम अरातीयतो श्रुति स्वाहा। ओम निदहाति वेदः शिखायैव षट्। ओम सनपरिषदि कवचाय हुम। ओम दुर्गाणि विश्वानेत्रत्रयाय षट्। ओम नामीवसिन्धुदात्रिः अस्त्राय फट। ओम अथ ध्यानं विद्युद्दामसमप्रभामृगतिस्कन्दस्थिताभीषणां कन्याविक्रमालखेडव्रतस्थावरासेवितां हस्तैश्चक्रगदाशकेटजगां शापं गुणन्दर्दिनीं बिभ्राणाम् अनलात्मिकां चितरां दुर्गां त्रिनेत्रां भजे। ओम प्रदक्षिण नमस्कार पुष्पांजलि प्रदानं च करिष्ये। ओम ह्रीं दुर्गायै नमः। ओम आपदमे ओम ओम ह्रीं दुर्गायै नमः। ओम ह्रीं दुर्गायै नमः। ओम ह्रीं दुर्गायै नमः। ओम मारय मारय मां रक्ष रक्ष स्वाहा। ओम ह्रीं दुर्गे अग्निनिलये मम शत्रून् मारय मारय मां रक्ष रक्ष स्वाहा। ओम ह्रीं दुर्गे अग्निनिलये मम शत्रून् मारय मारय मां रक्ष रक्ष स्वाहा। ओम ह्रीं दुर्गे अग्निनिलये मम शत्रून् मारय मारय मां रक्ष रक्ष स्वाहा। ओम ह्रीं दुर्गे अग्निनिलये मम शत्रून् मारय मारय मां रक्ष रक्ष स्वाहा। ओम जातवेदसे सर्वमसोमराधीयदोराहादिवेदः सर्वपदसति दुर्गाणि विश्वानावेव सिन्धुर्दाचग्निः। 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 जातवेदसेतनवामसमरातीयतो सनः परशदति दुर्गाणि विश्वानामेव सिन्धुर्जात्यग्निः। ॐ तामग्निवर्णात्मसाज्वलन्तीमैरोचनीकर्मले दुर्गा देवीं चरणमहं प्रपद्ये सुधराचरसे नमः सुधराचरसे नमो नमः। ॐ तामग्निवर्णान्तमसाज्वलन्तीमयीरोचनीकर्मबले दुर्गा देवीं शरणमहं प्रपद्ये सुधराचरसे नमः सुधराचरसे नमो नमः। ॐ तामग्निवर्णान्तमसाज्वलन्तीमयीरोचनीकर्मबले दुर्गा देवीं शरणमहं प्रपद्ये सुधराचरसे नमः सुधराचरसे नमो नमः। ॐ तामग्निवर्णान्तमसाज्वलन्तीमयीरोचनीकर्मबले दुर्गां देवीं शरणमहं प्रपद्ये सुधराचरसे नमः सुधराचरसे नमो नमः। ॐ तामग्निवर्णान्तमसाज्वलन्तीमयीरोचनीकर्मबले दुर्गां देवीं शरणमहं प्रपद्ये सुधराचरसे नमः सुधराचरसे नमो नमः। ॐ तामग्निवर्णान्तमसाज्वलन्तीमयीरोचनीकर्मबले दुर्गां देवीं शरणमहं प्रपद्ये सुधराचरसे नमः सुधराचरसे नमो नमः। ॐ अग्ने त्वं पारायानव्योऽस्मान् स्वस्ति विरति दुर्गाणि विश्वा पूष पृथ्वी बहुलान् उर्वी भवा त्वकायतनयाशियोः। ॐ अग्ने त्वं पारायानव्योऽस्मान् स्वस्ति विरति दुर्गाणि विश्वा पूष पृथ्वी बहुलान् उर्वी भवा त्वकायतनयाशियोः। ॐ अग्ने त्वं पारायानव्योऽस्मान् स्वस्ति विरति दुर्गाणि विश्वा पूष पृथ्वी बहुलान् उर्वी भवा त्वकायतनयाशियोः। ॐ अग्ने त्वं पारायानव्योऽस्मान् स्वस्ति विरति दुर्गाणि विश्वा पूष पृथ्वी बहुलान् उर्वी भवा त्वकायतनयाशियोः। ॐ अग्ने त्वं पारायानव्योऽस्मान् स्वस्ति विरति दुर्गाणि विश्वा पूष पृथ्वी बहुलान् उर्वी भवा त्वकायतनयाशियोः। ॐ अग्ने त्वं पारायानव्योऽस्मान् स्वस्ति विरति दुर्गाणि विश्वा पूष पृथ्वी बहुलान् उर्वी भवा त्वकायतनयाशियोः। ॐ ओम विश्वानिनो दुर्गः जातवेदसिन्धुन्नावादुरितादिवर्षे अग्रे त्रिवनमासागणानोऽस्माकं बोधिविदातनो नाम। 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 ओम अग्ने त्वं पारय। ओम विश्वानिनो दुर्गः जातवेदसिन्धुन्नावादुरितादिवर्षे अग्रे त्रिवनमासागणानोऽस्माकं बोधिविदातनो नाम। ओम व्रतनाजितकुन्दहमानमुग्रमकनिगं होवेम परमात्मस्तात् सनः परसदति दुर्गाणि विश्वाक्षामदेवोति दुरितात्यग्निः। ओम व्रतनाजितकुन्दहमानमुग्रमकनिगं होवेम परमात्मस्तात् सनः परसदति दुर्गाणि विश्वाक्षामदेवोति दुरितात्यग्निः। ओम व्रतनाजितकुन्दहमानमुग्रमकनिगं होवेम परमात्मस्तात् सनः परसदति दुर्गाणि विश्वाक्षामदेवो अतिदुरितात्यग्निः। ओम व्रतनाजितकुन्दहमानमुग्रमकनिगं होवेम परमात्मस्तात् सनः परसदति दुर्गाणि विश्वाक्षामदेवो अतिदुरितात्यग्निः। ओम कात्यायन्ये च विद्महे कन्याकुमारी च धीमहि तन्नो दुर्गा प्रचोदयात्। च विद्महे कन्याकुमारी च धीमहि तन्नो दुर्गा प्रचोदयात्। ॐ कात्यायने च विद्महे कन्याकुमारी च धीमहि तन्नो दुर्गा प्रचोदयात्। Thank you. घोरे संग्रामे रिपुसङ्कटे अग्निचौरनिपातेन सर्वग्रहनिवारणे सर्वग्रहनिवारण्यो नमः। ओम आपदो मे नाशय नाशय संपदो मे प्रापय प्रापय सकलमनोरथान् साधय साधय। येहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरासितरसे नमः सुतरासितरसे नमो नमः। श्री पंचदुर्गा परमेश्वर्यै नमो नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम दुर्गेषु विषमेषु त्वं संग्रामेषु वनेषु च मोहयित्वा प्रपद्यन्ते तेषां मे अभयं कुरु तेषां मे अभयं कुरु। ओं नमः। ओम आपदो मे नाशय नाशय संपदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय। येहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरासितरसे नमः सुतरासितरसे नमो नमः। श्री पंचदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम क्षीरेण स्नापिता देवी चन्दनेन अनुलेपिता बिल्वपत्रार्चिता देवी दुर्गेऽहं शरणं गतः दुर्गेऽहं शरणं गतो नमः। ओम आपदं मे नाशय नाशय संपदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय। येहि दुर्गां देवीं शरणमहं प्रपद्ये। श्री नमो नमः। श्री पंचदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम ऋग्वेदे द्वेधा देवी काश्यपेन उदाहृता जातवेद प्रभा गौरी जातवेदसे। ओम आपदं मे नाशय नाशय संपदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय। येहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरासितरसे नमः सुतरासितरसे नमो नमः। श्री पंचदुर्गा परमेश्वर्यै नमो नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम सुरासुरे द्विजवरे विराजोरगराक्षसैः राति भयमुत्पन्ना राति यतो निदाहति वेदः। ओम आपदो मे नाशय नाशय संपदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय। येहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरासितरसे नमः सुतरासितरसे नमो नमः। श्री पंचदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। राजद्वारे पदे घोरे संग्रामेषु जगौतमी सर्वं रक्षन्तु दुरितं सर्वसनपर्षति दुर्गाणि विश्वाः। ओम आपदं मे नाशय नाशय संपदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय। येहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरासितरसे नमः सुतरासितरसे नमः। श्री पंचदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम महद्भयसमुत्पन्ने सुरन्ति च जपन्ति च सर्वं धारयति दुर्गा नावेव सिन्धुं दुर्दातिग्निः। ओम आपदं मे नाशय नाशय संपदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय। येहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरासितरसे नमः सुतरासितरसे नमो नमः। श्री पंचदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम एवं समञ्ज दुर्गायाः पठन्ति च शृणोति च त्रिषु लोकेषु विख्यातं त्रिषु लोकेषु पूजिताम्। आपदं मे नाशय नाशय संपदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय। येहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरासितरसे नमः सुतरासितरसे नमो नमः। श्री पंचदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम अपुत्रो लभते पुत्रान् धनहीनो धनं लभेत् अचक्षु लभते चक्षुबद्धो मुच्येत बन्धनात् ददातु सर्वकामांशो नारायणि नमोऽस्तुते। ओम आपदं मे नाशय नाशय संपदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय। येहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरासितरसे नमः सुतरासितरसे नमो नमः। श्री पंचदुर्गा परमेश्वर्यै नमो नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम सर्वाबाधा प्रशमनी त्रिलोक्यसाखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैर्विनाशनम्। ओम आपदं मे नाशय नाशय संपदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय। येहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरासितरसे नमः सुतरासितरसे नमो नमः। श्री पंचदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम सर्वाबाधा प्रशमनी सर्वशत्रुविनाशिनी सर्वसिद्धिकरी देवी पंचदुर्गा नमोऽस्तुते। ओम आपदं मे नाशय नाशय संपदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय। येहि दुर्गां देवीं शरणमहं प्रपद्ये। श्री पंचदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम पंचदुर्गा नमस्कारं सर्वविघ्ननिक्रन्दनं सर्वसिद्धिकरे देवी पंचदुर्गा नमोऽस्तुते। ओम आपदं मे नाशय नाशय सकलमनोरथान् साधय साधय। दुर्गां देवीं शरणमहं प्रपद्ये। सुतरासितरसे नमः सुतरासितरसे नमो नमः। श्री पंचदुर्गा परमेश्वर्यै नमो नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम इदन्ति यच्च दुर्गे भयं विन्दति मामिह भवमानविदज्जहि। ओम आपदं मे नाशय नाशय संपदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय। येहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरासितरसे नमः सुतरासितरसे नमो नमः। श्री पंचदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम अयं मे हसो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्शनः। ओम आपदं मे नाशय नाशय संपदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय। एहि एहि दुर्गां देवीं शरणमहं प्रपद्ये। श्रीपञ्चदुर्गा नमो नमः। श्रीपञ्चदुर्गा परमेश्वर्यै नमो नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम एतानि सोमपवमानस्मयु सत्यानि कृण्वन् द्रविणान्यश्वति जय शत्रुमन्दिके दूरके जय और्वेगविवतिमभयञ्जनस्मृति। ओम आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय। एहि एहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसितरसे नमः। सुतरसितरसे नमो नमः। श्रीपञ्चदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम यतो इन्द्रभयामहे ततो नो भयं हृदि मघवञ्छग्धि तव तन्नभूतिभिर्विद्विषो मृधो जहि। ओम आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय। एहि एहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसितरसे नमः। सुतरसितरसे नमो नमः। श्रीपञ्चदुर्गा परमेश्वर्यै नमो नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम संसृष्टन्दनभयं समाकृतमस्मभ्यं दत्तावरुणस्य मन्युः भियं ददानाहृदयेषु चन्द्रवापराजदासोपनिलयन्ता। ओम आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय। एहि एहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसितरसे नमः। सुतरसितरसे नमो नमः। श्रीपञ्चदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम ऋषभं मा समानानां सपत्नानां विरासयिं हन्तारं शत्रूणां गतिविराजं गोपतिङ्गवाम्। ओम आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय। एहि एहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसितरसे नमः। सुतरसितरसे नमो नमः। श्रीपञ्चदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम रोगानशेषानपहन्ति दुष्टारुष्टा तु कामा सकलानभीष्टान् वामाशिदानान् विबन्धराणां त्वामाशिदाय श्रेता प्रयान्ति। ओम आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय। एहि एहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसितरसे नमः। सुतरसितरसे नमो नमः। श्रीपञ्चदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम योगिनी योगिनी ओम ह्रीं योगेश्वरी योग भयंकरी सकलस्थावरजङ्गमस्य मुखहृदय मम वशमाकर्षय मम वशं कुरु कुरु स्वाहा। ओम आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय। एहि एहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसितरसे नमः। सुतरसितरसे नमो नमः। श्रीपञ्चदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं सौम्य निद्रां भगवतीं विष्णोरतुरतेजसः। ओम आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय। एहि एहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसितरसे नमः। सुतरसितरसे नमो नमः। श्रीपञ्चदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम सर्वेशी सर्वभयहारिणी सर्वमातः सन्तर्पय स्वभुवनानि तवेक्षणेन सम्भाव्यते जननयोरुगुलं बुधायि गच्छन्त्यभद्रभयहारिणि नागमम्बे। ओम आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय। एहि एहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसितरसे नमः। सुतरसितरसे नमो नमः। श्रीपञ्चदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम शूलेन पाहि नो देवी पाहि खड्गेन जाम्बिके घण्टासनेन पाहि जापज्ञानसनेन च। ओम आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय। एहि एहि दुर्गां देवीं शरणमहं प्रपद्ये। श्रीपञ्चदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम चक्रेण पाहि नो देवी खड्गेन जपुनी हिमां गदया ताडयास्माकम् अरीन् मर्दय मर्दय। ओम आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय। एहि एहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसितरसे नमः। सुतरसितरसे नमो नमः। श्रीपञ्चदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम प्राच्यां रक्षपदेजां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तदेश्वरी। ओम आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय। एहि एहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसितरसे नमः। सुतरसितरसे नमो नमः। श्रीपञ्चदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि जात्यन्तघोराणि ते रक्षा स्वान्तदा भवाम्। ओम आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान्। साधय साधय एहि एहि दुर्गां देवीं शरणमहं प्रपद्ये। श्री नमः स्वतरा सुतरसे नमो नमः। श्रीपञ्चदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम खड्गशूलगदादीनि आनिजासाणिदेम्बिके करपल्लवसङ्गीने स्मारक्षतर्वतः। ओम आपदं मे नाचय नाचय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय एहि एहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरा सुतरसे नमः सुतरा सुतरसे नमो नमः। श्रीपञ्चदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम अधिशङ्ककृपाणकीटबाणान् सदनशूरगदत्तनीतदाना मम महते महेशोत्तमाङ्गसंसा नवदुर्गा सदृशी श्री सुदुर्गा। ओम आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय एहि एहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरा सुतरसे नमो नमः। श्रीपञ्चदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम हेमप्रसायन्दगण्डान्तमोदरङ्गारिष्ठामिति हत्रां त्रिनेतां हेमाब्जसां पीतवस्त्रां प्रसन्नां दुर्गां देवीं देवरूपां नमामि। ओम आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय एहि एहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरा सुतरसे नमः सुतरा सुतरसे नमो नमः। श्रीपञ्चदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम संवर्णां भुजमध्यगां नयना सौदामिनीं सन्निभां चक्रं शङ्खवराभयानदेविन्दोकलां बिभ्रतीं ग्रीवेयाङ्गदहारकुण्डलधरामाखण्डमाद्यै सुधां ध्यायेन्द्यविनाश निवासिनीं भगवतीं पार्श्वस्य पञ्चाननां। ओम आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय एहि एहि दुर्गां देवीं शरणमहं प्रपद्ये। ओम सर्वमंगलमांगल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यंबके देवी नारायणि नमोस्तुते। ओम सृष्टिस्थिति विनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणी नमोस्तुते। ओम आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय एहि एहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरा सुतरसे नमो नमः। ओम आं ह्रीं क्लौं सौं दुं क्रों वनदुर्गे वरप्रदेहि मम हृदये कमले स्फुर स्फुर प्रस्फुर प्रस्फुर परमानन्दिनी वनवासिनी वशीकरण सम्मोहन प्रसादे वाक्प्रसादे वरदे वरदे आदिविष्णुसोदरे अखण्ड ब्रह्माण्डमये मम शत्रुं संहारे संहारय मम मनोरथ सिद्धिं गुरु गुरु वनदुर्गे अनर्गलमहिमे फट् स्वाहा। ओम आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय एहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरा सुतरसे नमः सुतरा सुतरसे नमो नमः। श्रीपञ्चदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। एतद्देवदनं सौम्यं लोचनेत्रे भूषितं पातु नः सर्वभूतेभ्यः भद्रकाली नमोस्तुते। ओम आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय दुर्गां देवीं शरणमहं प्रपद्ये। सुतरा सुतरसे नमः सुतरा सुतरसे नमो नमः। श्रीपञ्चदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भूतेभ्यस्त्राय नो देवी कात्यायनि नमोस्तुते। ओम आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय एहि एहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसे नमः सुतरा सुतरसे नमो नमः। श्रीपञ्चदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम ज्वालाकरालमत्युग्रमशेषासुरसूदनं त्रिशूलं पातु भेदेः भद्रकाली नमोस्तुते। आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय एहि एहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरा सुतरसे नमः सुतरा सुतरसे नमो नमः। श्रीपञ्चदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम विश्वेश्वरे त्वं प्रतिभासि विश्वं विश्वात्मकाधारे सीति विश्वं विश्वेशवन्द्या भूति भवन्ति विश्वाश्रयायेते भक्तिनम्राः। ओम आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय एहि एहि दुर्गां देवीं शरणमहं प्रपद्ये। सुतरा सुतरसे नमः सुतरा सुतरसे नमो नमः। श्रीपञ्चदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम यानि कानि च पापानि जन्मान्तरगतानि च तानि तानि विनश्यन्ति प्रदक्षिणपदे पदे। ओम आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान्। मनोरथान् साधय साधय एहि ऐ दुर्गां देवीं चरणमहं प्रपद्ये सुतरासि तरसि नमः सुतरासि तरसि नमो नमः। श्रीपञ्चदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कारं पुष्पाञ्जलिं समर्पयामि। ओम ऋणरोगादिदारिद्र्यमवाष्पापक्षदं मृत्यवः भयशोकमनस्तापानश्चन्दमम सर्वदा। आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय एहि एहि दुर्गां देवीं चरणमहं प्रपद्ये नमो नमः। श्रीपञ्चदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम मेधासि देवी विद्याकुलशास्त्रसारा दुर्गासि दुर्गमो सागरनोरसंगा श्री कैडवारि हृदय कदादिवासा गौरी तुमैव शिजमूलकल प्रतिष्ठा। नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय एहि एहि दुर्गां देवीं शरणमहं प्रपद्ये सुतरासि तरसि नमः सुतरासि तरसि नमो नमः। श्रीपञ्चदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम दुर्गे सुदाहरधिवीधिमशेषजन्तोः स्वस्ते सुदामधिपदेव शुभां ददासि दारिद्र्य दुःख भयहारिणिका सुधन्या सर्वोपकारकणा सदार्थजित्ता। आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय दुर्गां देवीं शरणमहं प्रपद्ये सुतरासि तरसि नमः सुतरासि तरसि नमो नमः। दुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम देवी प्रसीद परिपालयनो रिभीते नित्यां यदा सर्वदा तुन्नैव सद्यः पापान् सर्वजगदां विश्वं नयाशोत्पादपापजनिताश महोपसर्गान्। ओम आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय एहि एहि दुर्गां देवीं शरणमहं प्रपद्ये सुतरासि तरसि नमः सुतरासि तरसि नमो नमः। श्रीपञ्चदुर्गा परमेश्वर्यै नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम शरणागत दीनार्थ परत्राणपरायणे सर्वस्यार्थ हरे देवी नारायण नमोस्तुते। सम्पदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय एहि एहि दुर्गां देवीं शरणमहं प्रपद्ये सुतरासि तरसि नमः सुतरासि तरसि नमो नमः। श्रीपञ्चदुर्गा परमेश्वर्यै नमो नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय एहि एहि दुर्गां देवीं शरणमहं प्रपद्ये श्रीपञ्चदुर्गा सुतरासि नमो नमः। श्रीपञ्चदुर्गा परमेश्वर्यै नमो नमः। प्रदक्षिणा नमस्कार पुष्पाञ्जलिं समर्पयामि। ओम तामग्निवर्णात्मसाधु नन्दिवैरोजनीकर्मफलेषु जुषाः दुर्गां देवीं शरणमहं प्रपद्ये सुतरासि तरसे नमः सुतरासि तरसे नमो नमः। आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् ओम अग्ने त्वं वारयानव्योऽस्मान् स्वस्ति विदर्भान् विश्वा पूष पृथ्वी बहुलानुर्वी भवातोकायतनयायशयोः। ओम विश्वान्नो दुर्गः जातवेदसिन्धननावादरुतातिपर्षि अग्ने सागणानोऽस्माकं देवतातनो नाम। ओम प्रधनानितकुमुदमानमुग्रमग्निकुं भूविं परमाससाद तनपरसति दुर्गाण विश्वाक्षाम देवो तिरुदादग्निः। आपदं मे नाशय नाशय सम्पदं मे प्रापय प्रापय सकलमनोरथान् साधय साधय एहि एहि दुर्गां देवीं शरणमहं प्रपद्ये सुतरासि तरसे नमः सुतरासि तरसे नमो नमः। ओम दुर्गां ध्यायत दुर्गतिप्रशमनीं दुर्वादन श्यामलां चन्द्रचन्द्रशेखरान्द्रेणामापीतवासवसां चक्रं शङ्खमिषं धनञ्जनदीं कोदण्डबाणांशयोः मुद्रेकावेकामुदे सकटीबद्धाभिषतामयोः आपदं मे नाशय नाशय। हां आता दल मनशांनी सालान पांच प्रदक्षिणा नमस्कार घालका। दल मनशान जेतरी बायल मनशांनी सालान गोंदळ करनशीची अनुकूल करून घेवन पांच प्रदक्षिणा नमस्कार घालका। हरि ओम हिरण्यवर्णां ऋणीं सुवर्णरजतसृजां चंद्रां रमणीं लक्ष्मीं जातवेदो आवह। तां मावह जातवेदो लक्ष्मीं नवगामिनीं यस्यां हिरण्यविन्देयं गामश्वमृषानहम् अश्वपूर्णावृतमध्यां श्रीनाथप्रमोदिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीनुषदाम्। यजदाचरन्तीं श्रियं लोके देवजुषामधारां तां पद्मिनीं शरणमहं पर्वते लक्ष्मीर्मेषदां त्वारुणोमि। आदित्यवर्णेन पदोनि धातु वनस्पति सौवृक्षोत बिल्वः तस्य फलान्तपसानुतन्तु मायान्तराया च बाह्या लक्ष्मीः उपैतु मा देवतककीर्तिशुणिना सह प्रादुर्भूतोऽसुराश्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे। तद्विभासामलां ज्येष्ठां लक्ष्मीनाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् मे गृहात्। गन्धद्वारान्तरादशान्तपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां दाम्यहोपहे श्रियं मनसा कामाकोतिं वाच सत्यं वशीमहि पशूनानुपमन्यस्य महेश्वरेदामशाः कर्दमेन प्रजाभूता मयि सम्भव कर्तमा श्रियं वासय मे कुले मातरं पद्ममालिनी आपसृजन्तिग्धानि क्लीदो समे गृहे निज देवी मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करणीं पुष्णीं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रबोधिङ्गावो दास्यो स्वानन्देयं वृषानहं यश्वजिप्रेतो भूत्वा जुहुयादाजमनुहं सूक्तं मञ्जधरच्छञ्च श्रीकामसहतं जपेत्। पद्मानने पद्मिनि पद्मसंसे पद्मप्रिये पद्मधराय दाक्षी विश्वप्रिये विश्वमनोनुकूले तत्पादपद्ममयि सन्निधत्स्व। पद्मानने पद्म ऊरु पद्माक्षी पद्मसम्भवे तन्मे पद्माक्षी न सौख्यं लभाम्यहम्। अश्वदायी गोदायी धनदायी महाधने धनं मे सदां देवी सर्वकामांशदेहि मे। पुत्रपौत्रधनं धान्यमस्यश्वातिकवेरदं प्रजानां भवसि माता आयुष्मन्तं करोतु मे। धनमग्निर्धनं वायुर्धनं सूर्यो धनमसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्विना वै न ते सोमं पिबसोमं पिबुधवृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनाः। न क्रोधो न मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत्। सरसिजनिलये सरोजहस्ते दूरधराजगन्धमाले शोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिपरिप्रसीदमह्यं विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभां। महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। आनन्दकर्दमशैव जिक्लीतविवशदा विशेषपुत्राश स्वयं श्रीर्देवी देवताः श्रीवर्चस्वायुष्यमारोग्यमविधाजकुमारमहेति धनं धान्यं पशुं भवपुत्रलाभं संवत्सरं दीर्घमायुः ऋणरोगानि दारिद्र्यपापक्षतमुपमः भयशोकमनस्तापा नश्यन्तु मम सर्वदा। बोलस महाराज रुपये बोलस। पुष्पांजलि घालू तन्नी तशें पूण केलां आनी प्रदर्शन सुरू करून ती। पुरुष वर्गांनी नमस्कार केलेले तशी मागच्या रबुका बट मामा तुमच्या कडेन कृष्णार्पण करता ती। आतां दलमन शाले जलालेनी यथास्थान रियासीर कडेन वचून रपचें केलेले नमस्कार कृष्णार्पण करच्याक बट मामा तुमगेले येवन घेवन कृष्णार्पण करतात। बायल मनशांनी प्रारंभ करूं येता। तुमकां महालक्ष्मी अष्टकेत म्हण लेखता ते सांगताची 5 प्रदक्षिण काडला जालें। नमस्ते सुमहामाये शंखचक्रगदाहस्ते सर्वदुष्टभयंकरी सर्वदुःखहरे देवी। मंत्रमूर्ते महादेवी महालक्ष्मी नमोस्तुते। आदिशक्ति महेश्वरी योगजीभूतसंभूते महालक्ष्मी नमोस्तुते। महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमोस्तुते। श्रीदे देवी परब्रह्मस्वरूपिणी परमेशी। महालक्ष्मी नमोस्तुते। धरे देवी नानालङ्कारभूषिते जगन्माता महालक्ष्मी नमोस्तुते। हरि ओम। अहं रुद्रैर्विशरामि हमादित्यरुदशदेवैः अहं मित्रावरुणो भाविपर्म्यहं इन्द्राग्नि अहं शृणो भा अहं सोममानसं विपर्म्यहं दुष्टारं दुभूषणं भगम् अहं दधामि द्रविणं भीष्मदे दुभ्राव्येजमानाय संभवते अहं राष्ट्रे सङ्गमनिवसो नानिकदुषे प्रथमाय्यानां तां मा देवाव्यरुद्रुद्रा भूरिस्ताद्रां भूर्याविषयन्तीं मया सोन्नमदेव पश्यते प्राणिदेहो दुग्धम् अमन्दौ मान्दौ पक्षेन्द्रहृदयसूदरद्यवते वदामि अहमेव स्वयमिदं वदामि जुष्टं देवेभिर्धमानुषेभिः यं काम एतन्तमुद्रं कृणोमिदं ब्रह्माणं तं शब्दं सुमेधाम् अहं रुद्राय धनुरातनोमि ब्रह्मद्विशेषरवे हन्तवाहु अहञ्जनाय मदं कृणोमि हन्त्या वा पृथिवीयाविवेश अहं सुवे पितरमसमूर्धनो मयोनिरसुवान्तसमुद्रे ततो विदिष्टे भुवनान्विशोदामून्द्यावशृणोपसृजामि अहमेव वादैव प्रवाम्यारभमाणा भुवनानि विश्वाः परो दिवा प्रयेना पृथिव्यै तावती महिरा संबभूव। नमस्कार करून ताम् आवह जातवेदो लक्ष्मीर्मनपगामिनीं। जातवेदा म्हळ्यार लक्ष्मीक एक नाम तस्य गुण तो येव का म्हणून सांगून हिरण्य सुलतान आपोत तसले आज जातवेदसे सुनमाम सोम म्हणून सांगून पंचदुर्गा मंत्र अत्यंत जावन असेल तसली पंचदुर्गा भितर एक जातवेद अशी जातवेदा म्हणत असेल ते उपासना खंयची की ते परमात्माक मूल जावन असेल तो लक्ष्मी नरसिंहाल उपासना आजी हांगा पंचदुर्गा नमस्कार कर केन्नाय शरणागती अत्यंत व्हड आमगेले कसान अपराध आसल्यार तो क्षम कोरका म्हूण सांगून दंडवत प्रणाम जावन ताका एक आयल म्हूण जालें। प्रदक्षिणा म्हळ्यार अत्यंत व्हड सांगितलें तसेल तसलें प्रकर्षेण यदि दद्या दक्षिणा कसलें आमी दिवका जाल्यार एक अत्यंत उत्कृश्ट रुपार दिवच्याक आमगेलें कसलें ना भक्त न्ही आमगेले श्रद्धा आमगेले देहदंडन मात्र। तशी आज हे पर्वकालाचेर स्वाम्याल चातुर्मासु शोभकृत संवत्सरांतु हे शोभनवत्सरा भितर विशेष जावन श्रावण मासांतु मंगळार जावन आजी पंचदुर्गा हवन इत्यादिक ताजी विशेष जावन पंचदुर्गा नमस्कार इत्यादी केलेलो आसा। परमात्मा विशेष जावन अनुग्रह कोरका संस्थाना खातीर आमी मागचे प्रसाद कसलें म्हळ्यार संस्थानाक हांगा आमगेलो व्हड समय मस्त दिक्का इत्यादिक जलल तसलो जागो त्या कालाचेर खंयचे की घडच्यान तसलें जालें त्या मान्य सगळ्यांची एक अधिवक्ता वकिलान इत्यादिक स्वाम्यांकच एक तांगे स्थानाकच म्हळ्यार प्रश्न केलो तसलो एक जागो होच बेंगलोर महानगर। तशी कसो दोश आसल्यार आमगे समाजाचो आज आमी प्रदक्षिण काण त्या देवा लागीं मागचें ते सर्व दोश दूर करका स्वाम्यालो विशेष अनुग्रह तांगेले परमप्रिय शिष्यांक आसत तांगेले मार्गदर्शनारी तांगेले दिव्य उपस्थितीरी हो आज कार्यक्रम चला। नभूतः हाजे फुडें ह्या प्रमाणाचेर प्रितीन भक्तीन स्वाम्यान उपस्थिती आसून हांव पळयनी आजी चंदायर जाला देवान विशेष जावन स्वाम्याला आमी मागचें तुमगेल प्रिती तुमगेलो अनुग्रह हे बेंगलोर भेंडे मान न्हय सगळे आमगेले समाजाचेरीची स्वाम्यान विशेष प्रिती दिवका विशेष अनुग्रहाक आमकां पात्र कोरका ते मान न्हय श्रीशांगरी भक्तीं हरिदासदास्यं प्रपन्न मंत्रार्थ दृढैकनिष्ठां गुरोस्मृतीं निर्मल बोधबुद्धीं प्रदेहि मातः परमं पदं श्रीः म्हूण गुरुलें दास्यत्व गुरुने एक पयली एक निष्ठा त्या मान न्हय गुरोराज्ञां न लंघयेत म्हूण केन्नाय गुरुली आज्ञा लंघन केलेले कसलेय दोश आसच्या पुरो गुरू बदल उलयलेलो दोश आसच्या पुरो विंगडान उलयतना आयकून आमी न्हू बैसून ताका एक जबाब दिना नातील तसलें जाल्यार एक आमगेलें एक हें म्हणटा मनुष्यत्व दाखयना अशें आमी न्हू तटस्थ जावं ती बाई दोशूच अशी कसल दोश आसल्यार तो सर्व दोश दूर कोरका म्हणल्यार कितें जावन ते जगन्मातालय ती केन्नाय कशी म्हळ्यार प्रश्टेतम तमोभिमानिने दुंदुर्गा इरमा यद्रा सुद्दां दाखोवच न्हय प्रभावळी मातशें के देवा मातशी दुर्ग म्हळ्यार तशें करून दुर्गा दुर्गार्थी नाशिणी सर्व दुर्गती आमकां दूर कोरका स्वाम्याल देवालो अनुग्रह आमकां केन्नाय बेड्डे भितर मेळतच जावका सगळे समाजाक विशेष जावन हांगा नाना गोत्रे वैदिक अबाल वृद्ध स्त्री पुरुष तशीच गृहस्थ प्रमुख मातृवर्ग संसंचरणू इत्यादिकान येवन हे पुऱ्या कार्यक्रमाक भाग जाल्याचे तशें आमगे सगळे समाजाक भाग जावच्या असाध्य जिले गांवांत परगांवांत देशांत विदेशांत राबून जाल्यार तांणी तांगेलें मन हांगा दवरून काम केलेलें आसा ते देखून कायेन वाचा मनसेंद्रियर्वा बुद्ध्यात्मना वा प्रदे स्वभावात म्हूण आमगेलें कायान वाचान मनसान नामे आमगेले खंयचे इंद्रियान जाल्यार आमी एक देवाक सेवा केलेले ते पुण्य आमकां ते नारायणा समर्पण केलेलें देवान आमकां अनुग्रह कोरका स्वाम्याल मार्गदर्शनार जालेलें कसलेंय चड उणें वैदिकाल संबंदी जायत गृहस्थ प्रमुखा संबंदी जायत नावे खंयचेय दिलेलें देवाक अर्पण केलेलें कसलेंय चड उणें दोश आसल्यार देवान अनुग्रह खातीर जावन हें सर्व दोश माफी करचें आनी आमकां विशेष रुपान करतना मुखा वयलें देव धर्म करतसने अनुग्रह की सगळेच आमगे समाजाकची स्वाम्यान विशेष प्रीती गुरुविन गुलाम नागवतनक दुरयदन्न मुकुती म्हूण तशें करून स्वाम्यालो अनुग्रह आसल्यार मात्र आमकां देवालो अनुग्रह मेळचो तसो तें तावळ सांगल्या वरी जातवेदसे सुनवाम सोमम तसलो महालक्ष्मी जाल्यार सुनवाम सोमम म्हूण येतना पवमाना भितर पास मुख्य प्राण येवचो तशें करून मुख्य प्राणांतर्गत त्या लक्ष्मी नरसिंहान दुर्गांतर्गत लक्ष्मी नरसिंहान। स्वाम्यान मुखांतर राबून आमकां अनुग्रह करता म्हूण देवाला प्रार्थना करता. तशीची कृष्ण परमात्मा, तशीची लक्ष्मी नरसिंहा, तशी चार आज धडकेलेली आमगेले सर्वांगेली आपशी जावन आशिल्ले दुर्गेली दुर्गास्वरूप जावन आशिल्ली महालक्ष्मीली प्रार्थना करून घेता ती विशेष जावन आमगेले मुक्कामा वेळेर नाना प्रकाराचे सेवा जामका तुगेले दय आमगेचेर जामका मनांत एक संकल्प करून नाना प्रकाराचेर सेवा करून येयल्या ती तशीची हे वेळेक तुगेले दय एक पात्र जामका हे बेंगळूर नगरीन आमगेले हे शाखा मठांत नाना प्रकाराचेर हे याग सर्वय तूं करून घेतल्या तुगेले दयेक आमी पात्र जामका जाल्यार अत्यपूर्वजान आमचो तो हे चातुर्मासा वेळेक सहस्रचंडिका याग जामका म्हूण संकल्प करून कालचे दिसा देखून ताजे पुर्वांग जावन सगळेची अदीक मासू तशीच हे श्रावण कसरकी श्रावण म्हणल्यार तुका एक प्राधान्य आमगेले समाजांत एक प्राधान्य परिकल्पन करून आराधन करून येयल्यान ते हे सगळे मासांत पारायण करून कालच्या दिसा प्रारंभ केलेले तशीच आयच्या दिसा जाल्या देवा तशी देवी हेच वेळेर तुगेली पेरच्या दिसा कसरकी एक मनांत आमगेले समाजाक एक देवीलो आनीक आमगेले समाजाचो आमगेले समाजाक बांधवालो एक अविनाभाव संबंध म्हूण सांगुयात. आमी विशेष आराधना आमगेले गोंयांत आसूचेनच आमकां खंयच्यो लक्ष्मी नरसिंह कुलदेव जावन आसलेले री ताजे पल्लव जावन शांतादुर्ग की विजयदुर्ग की इति सर्वै कुलावी हांव तूं आस मात्र न्हय आमी सर्वै सारस्वत म्हूण सांगून घेवची हे सारस्वतांक कसले सरस्वती पुत्र तशें आमगेले अविनाभाव संबंद आसा. केन्नाय एक प्रश्न खंयचेय पळयल्यार देवील कसलकीची उणेपण आराधनेंत उणेपण आमकां समाजाक दिसता आसा. विशेष जावन आराधन जामकां म्हूण एक संकल्पानय सहस्रचंडिका करची म्हूण संकल्प करून केलेली तशीची कसलकीच मनां दिसन की वैदिकान मात्र न्हय जनपदान जेलेली मेल तुगेलें आराधन करचें तशें जामकां कित्याक तांगेले मनान जेलेली शुद्ध आसा जाल्यार मात्र तांगेले मन कशें आसता त्या वेळ मात्र तूं प्रसन्न जमचें तुगेले अनुग्रह प्राप्ती जमचें तशें एक संकल्पान आयच्या दिसाक कालचे निर्णय देवा कसरकीच एक सान म्हणटा कुरका म्हणलें की दुर्गा नमस्कार तूं आज होड प्रकाराचेर करून घेतल्या मात्र न्हय फायच्या दिसा जाल्यार कसरकीची लक्ष्मी नारायण हृदय आमकां विशेष आमी माध्वान तातूंत मात्र न्हय आमगेले मठान जाल्यार कसरकी सुकृतेन स्वाम्याल काला दुकुनूची प्रारंभ करून प्रति शुक्रारा आमगेले बणकीची ताचें पारायण करचें ताज्या जाल्यार सांजवेळेर पुष्पार्चन की पुष्पांजली की तशीची परा दिसाक सर्वांगेले मेळ त्रिकाल पुजा करची म्हणून संकल्प केलो आसा. तशीच आयच्या दिसा तूं चांद्रुपार केलें आसा फायच्या दिसा परान दिसा जाल्यार चंद्रुपार करून घेमका मात्र न्हय आज दुर्गा नमस्कार म्हूण आमकां कसलेची तुगेली आमकां दिमच्याक असाध्य आमकां दिमच्या जमचें म्हणल्यार तूं दिल्लें हें देह हे देहाक दंडन दिमचें म्हणल्यार ताज्या पशी व्हड कसले नाती तुगेले सर्वय तुवें आमकां धरचें तुवें सगळे देह आमगेले आसूचें ना भूमी तुगेली स्वरूप ती ते भूमीन धरचें तशें ते नमस्कार करून तुगेले चरणांक समर्पण केल्या देहदंड दिवन विशेष जावन आमी खंयच्या रुपार अपराध केलो नासलें जाल्यार नाजाल्यार आराधने कसलें उणेपण जालें नासलें जाल्यार ते सर्वय निवारण करून हे बेंगळूर नगरीत जाल्यार मस्त तूं बरेंपण केलें नासा मस्त बरेंपण करचें तशें केलें नासा खंयच्या रुपार चड उणें जालें नासच्या पर मस्त कार्यक्रम तूं कसलकी स्वाम्याल मनांकी नाजाल्यार इन्नी विशयान जाल्यार खंयच्याय रुपार दुख्ख जालें नासलें ते सर्वय दूर करून आज दिलेले समाजा बांधवान सर्वांनी मेळ केलेली आराधनेन तूं स्विकार करून आमकां विशेष आमगेले समाजा उद्धार करका पेंटेक उद्धार करका मुखार जमचें सर्व कामय चंद्रुपार जावन कसकी सहस्रचंडी पूर्णाहुती की इन्नी तर काम आसा ते सर्वे निर्विघ्नान चलासून तुगेल दयेन चलता म्हूण तूं आमकां अनुग्रह करता म्हूण एक विशेष अनुग्रह तूं आमगेचेर आसा म्हूण तूं तें दाखोवन दिमकां मात्र न्हय तुगेल दयेक आमी पात्र जावची तशी आनी केजरी अशी सेवा करची तशी भाग्य समाज बांधवाक करान करून तुगेले अनुग्रह आमी पात्र जाल्ल्यान ती आमकां बर करता तूं म्हूण सगळो विश्वास दृढ करून अनुग्रह करचेला आसी तुका प्रार्थना तुका प्रसाद दिता. जजमेंट 10 वर्ष पुढे स्वामी त्या पण पूजे करू स्वामी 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 देवस्थित स्वामी अरे देवस्थित त्याला बड माफ करतो तुमका महिना स्वामी त्या काय बड माफ करतो धर्म संचार स्वामी देवाल स्वाम्याल देव महिना सुदेश आपला समजून पावले प्रिव्ही काउन्सिल संकाल सुदेश सांगितलं म्हणून घासपडले संकाल विलोम जना विषय तू काय करतो सांगीन देवानाला तुझे प्रेरणा सबळाची जनपदाके कळलं आशीर्वाद गुरु आशीर्वाद Ayo, Maldi. सामने वायर है। ಫ್ಯಾನ ಫ್ಯಾನ ಫ್ಯಾನ್ ಒಂಜಲ್ಲ.